गणेशपुराणम् उपासनाखण्ड 90तमोऽध्यायः। नारदस्योपदेशानुसारं शेषेण कृतं तपः गणेशप्रसादनञ्च। नारदोवाच किमर्थमेवं जातोऽसि निस्तेजादुःखितो भृशम्। कथं भग्नशिराकस्याचरो प्रियतरं मुने। किं वाक्शब्दो गिरीशस्ते कारिगर्वस्त्वयाथ किं। वद यत्कारणं शेष प्रतीकारं पुरावदे। त्वां विना कारयेत् को नु चराचरयुतां धराम्। अनुक्तवती तस्मिंस्तु स्वयमेवाब्रवीन्मुनिः। उपायं नागराजस्य स्वस्थानप्रापकं शुभम्। नारद उवाच अवधारय मे वाक्यं शेषाशेषकलानिधे। सुपर्वाणश्च केशाद्या येन स्यो किङ्कर इव। धरिष्यसे धरामूर्ध्नि पुष्पमालामिवार्भकः। शेषोवाच किञ्चित् पुरातनं पुण्यम् आसीच्चेद्दर्शनं तव। अजन्यकस्मादग्रेऽपि सम्यङ् मे स्यान्न संशयः। अन्यथा कृतपुण्यानां दर्शनं तु कथं भवेत्। अतिविह्वलगात्रत्वात् अशक्तो भूमिधारणे। तं प्रयत्नं वद मुने येनाहं स्यां यथा पुरा। नारद उवाच भने महामनुं तेद्य तस्य देवस्य नागराट्। यस्य प्रसादादिन्द्राद्यास्तत्तत्पदमवाप्नुवन्। केशायदाज्ञया शेष सृष्टिस्थित्यन्तकारिणः। यस्मिन् प्रसन्ने सर्वेशे पूर्वावस्थामवाप्स्यसि। कारुण्यं तव दृष्ट्वैव क्लिन्नं मे सर्वमानसम्। अत षडाक्षरं मन्त्रं गणेशस्य ददामि ते। अस्यानुष्ठानमात्रेण प्रत्यक्षस्ते गजाननः। सर्वान् विधास्यते कामान् यान् यां वृणुषे ततः। क उवाच कृत्वोपदेशं शेषाय नारदोऽन्तर्हितोऽभवत्। शेषोऽपि तपसे कृत्वा निश्चयं परमं शुभम्। निरुद्ध शेषकर्णो ध्यात्वा देवं गजाननं। जजाप परमं मन्त्रं सहस्रपरिवत्सरम्। तदन्ते पुरतो पश्येत् देवदेवं गजाननम्। सिंहारूढं त्रिनेत्रं दशभुजमुरगं। कुण्डले चाङ्गदे च मुक्तामालां वहन्तं सुललितमुकुटं। रत्नमुद्राक्षसूत्रम् नानादेवर्षिवृन्दैरनुगतमनिशं। वक्रतुण्डं गजास्यं भक्तेच्चोपात्तदेहं सुरनरपरदम्। चिन्तयेदेकदन्तम्। एवं गजाननस्तस्य दर्शनार्थं समायय। सिद्धिबुद्धियुतस्तादृग्यादृग्
ध्यातो हीनापुरा सहस्रसूर्यसदृशो दीप्त्याक्रान्तदिगन्तरः तेजसा तस्य शेषोऽपि दर्शितोऽन्ध इवाभवत् चकम्पे भयसंविघ्नो व्यग्रचित्तोऽतिविह्वलः स्वस्थो मुहूर्तमात्रेण चिन्तयामास चेतसि किमिदं तेज आयातं प्रलयानलसन्निभम् तच्चेदयेत सर्वलोकानिदं मामेव दक्ष्यति कल्याणे कर्मणि कथं क्रियमाणे शुभं भवेत् अथवा नारदेनोक्तं द्रक्ष्यामि गणनायकम् एवं चिन्ततुरेतस्मिन्नुवाच द्विरदानन मा भैकुतर्ककुशल वरदोऽहं समागतः यं ध्यायसि दिवारात्रो वृणु यत्ते हृदि स्थितम् अहमेव जगत्कर्ता पाता हर्ता किलेश्वर मत्तेजस भाति चन्द्रो वह्नि सूर्यश्च भानि च परब्रह्म स्वरूपोऽपि तपसा तव तोषितः आविर्भूतो वरं दातुं लोकोपकृतयेऽपि च त्वं तु मत्तो वरान् ब्रूहि यान् यान् कामयसेऽखिलान् शेषोवाच तेजसा धर्षितो देव द्रष्टुं वक्तुं च नोत्सहे अनुग्रहश्च पूर्णस्ते मयि सौम्या भवानघ कवच एवं सम्प्रार्थितस्तेन करुणाब्धिर्गजाननः अभवत् कोटिचन्द्राभः सौम्य तेजसुरेश्वर ततो वव्रे वरांशेषो नत्वा स्तुत्वा किलेश्वरः अनादिनिधनं देव वन्देऽहं गणनायकम् सर्वव्यापिनमीशानं जगत्कारणकारणं सर्वस्वरूपं विश्वेशं विश्ववन्द्यं नमाम्यहम् गजाननं गणाध्यक्षं गरुडेशस्तुतं विभुं गुणाधीशं गुणातीतं गणाधीशं नमाम्यहम् विद्यानामधीपं देवं देवदेवं सुरप्रियं सिद्धिबुद्धिप्रियं सर्वं सिद्धिदं मुक्तिदम् सर्वविघ्नहरं देवं नमामि गणनायकम् कवच एवं स्तुत्वा तु देवेशं वरदं द्विरदाननम् वरयामास यान् कामांस्तां शृणुष्व महामुने शेषोवाच अद्य धन्यं तपोज्ञानं पिता माता जनुर्मम देहो नेत्राणि भूरिणि मस्तकानि बहुनि च त्वां स्तोत्रं सम्प्रवृत्ताया धन्यस्य रसना मम कुलं शीलं च धन्यं मे त्वङ्घ्रियुगदर्शनात् अखण्डितं ते भजनं देहि मे खण्डविक्रम दुःखं किं किं नो वक्तव्यं सर्वज्ञे त्वयि विघ्नराट्
अकर्वगर्वकरणात् स्फुटितमस्तकमम मारुषा महेशेन स्फालितस्य महीतले नारदस्य प्रसादेन दृष्टं ते चरणाम्बुजम् इदानीं देवमेदेहि श्रेष्ठतां भुवनत्रये पाटवं सर्वशिरसि सामर्थ्यं धारणे भुवः अचलं देहि मे स्थानं दर्शनं ते निरन्तरम् सान्निध्यं शङ्करस्यापि कुलश्रेष्ठ्यं शिवेरतिम् गणपतिरुवाच यदि ते दशधा जातो मस्तको भुजगाधिप तदा सहस्रवदनः सहस्रफणिमण्डितः भविष्यसि जने ख्यातो यावच्चन्द्रार्कतारकाः धराधरण सामर्थ्यं दृढं तव भविष्यति पञ्चास्ये पञ्चशिरसि मत्प्रसादात् स्थितिं स्थिराम् लप्स्यसे भुजगश्रेष्ठ मत्सान्निध्यं निरन्तरम् अन्यत्ते वाञ्छितं शेष तदशेषं भविष्यति कवच एवं वरान् ददौ तस्मै स्वोदरे तं बबन्धः व्यालबद्धोदर इति नाम प्राप्य गजाननः शेषस्य मस्तके हस्तम् अभयार्थं ददौ विभुः स्वयं विराट् स्वरूपं स्वं शेषाय दर्शयन् भुवा शब्देनापूरयद्व्योम भूतलं विदिशं दिशः यस्य पादतले भूमिर्दिश श्रोत्रे क्षीणीरविः ओषध्यो यस्य रोमाणे नखा यस्य धराधराः मेघास्वेदोदकं यस्य प्रजनश्चतुराननः कुक्षौ यस्य जगत्सर्वं चत्वारश्चैव सागराः अनन्तनन एको योऽप्यनन्तनयनस्वराट् अनन्तरूपी चानन्तशक्तिरत्यन्तदीप्तिमान् यद्रामकोपे भान्ति स्म ब्रह्माण्डानि सहस्रशः दृष्ट्वा तं तादृशं शेष भीत्याभ्रान्त इवाभवत् प्रार्थयामास विघ्नेशं पुनः सौम्यो भवेति च ततो दश भुजो देवः सिंहारूढो भवच्च सः उवाच वरदो देवो नेदृग्दृष्टसूरैरपि मदनुग्रहतोदर्शी त्वया शेषाद्य भाग्यतः अचलं मयि ते स्थानं पातालेऽपि शिवेऽपि च मया दत्तं प्रसन्नेन धरपुष्पमिवाद्यगाम् शेषोवाच धरे धरां स्वशिरसि धरणीधर इत्यपि ममापि तेऽपि विख्यातं नामलोकेति विश्रुतम् अस्मिन् क्षेत्रे स्थिरो भूत्वा भक्तकामान् प्रपूरय ब्रह्मोवाच ओमिति तमत्वक्त्वा सो विघ्नेशोऽन्तर्दधे स्वयं शेषोऽपि तादृशी मूर्तिं कृत्वा स्थापयदादरात् अकरोत् बहुरत्नाढ्यं प्रासादं काञ्चनं शुभम् धरणीधर इत्येतन्नामास्य परिकल्पयत्
हरे शयनत्तां प्रायात् अवहत् पुष्पवद्धराम् स्थिरो भून्नाभिपद्मेऽपि विघ्नराजस्य भूषणम् एवं ते कथितो व्यास विघ्नेश महिमाद्भुतः प्रवालनगरे ख्यातो गणेशो धरणीधरः एतदर्थं हि शेषेण कृतमाराधनं विभोः एतदर्थं हि शेषेण कृतमाराधनं विभोः इति श्रीगणेशपुराणे उपासनाखण्डे शेषोपाख्याने 90तमोऽध्यायः।